नीलाञ्जनदीपं समर्पयामि देवतानां वन्दनं हरि ओम यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्यासन्ना देहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः ॐ राजाधिराजाय प्रतयसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय वयं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ स्वस्तितां राज्यं भौजं स्वराज्यं वैराज्यं पारमेश्वरं राज्यं महाराज्यमाधिपत्यमयं समन्तवर्याम् ईशान सार्वभौमः सर्वाणि च अन्ताः परार्धात् पृथिव्यै समुद्रपर्यन्ताय एकराळिति सरस्तेश श्लोको भिहितो मरुतः परिवेष्टारो मरुतस्यावसङ्ग्रहे आविद्विषस्य कामपेर् विश्वे देवाः सभासदैवी ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्कण्डसम्भूतं तन्नमामि शनैश्चरं ग्रहराज शनैश्चरदेवताभ्यो नमः प्रार्थनापूर्वकमन्त्रपुष्पाञ्जलिं समर्पयामि।